द्वाविंशाध्यायः। थव उवाच कानि तत्त्वानि विश्वेशसङ्ख्यातान्यृषिभिः प्रभो नवैकादशपञ्चत्रीनात्थत्वमिह शुश्रुमा। केचित् षड्विंशतिं प्राहुरपरे पञ्चविंशतिं सप्तैके नवषट् केचिच्चत्वार्येकादशापरे केचित् सप्तदश प्राहुः षोडशैके त्रयोदश। श्रीभगवानुवाच एतावत्त्वं हि सङ्ख्यानामृषयो यद्विवक्षया गायन्ति पृथगायुष्मन्निदन्नो वक्तुमर्हसि। युक्तयः सन्ति सर्वत्र भाषन्ते ब्राह्मणा यथा मायां मदीयामुद्गृह्य वदतां किन्नु दुर्घटम्। नैतदेवं यथार्थत्वं यदहं वच्मि तत्तथा एवं विवदतां हेतुः शक्तयो मे दुरत्ययाः। यासां व्यतिकरादासीद्विकल्पो वदतां पदम् प्राप्ते शमदमेव्येति वादस्तमनुशाम्यति। परस्परानुप्रवेशात्तत्त्वानां पुरुषर्षभ पौर्वापर्यप्रसङ्ख्यानं यथा वक्तुर्विवक्षितम्। एकस्मिन्नपि दृश्यन्ते प्रविष्टानीतराणि च पूर्वस्मिन् वा परस्मिन् वा तत्त्वे तत्त्वानि सर्वशः। पौवापर्यमथो मीषां प्रसङ्ख्यानमभीप्सताम् यथा विविक्तं यद्युक्तं गृह्णीमो युक्तिसम्भवात्। अनाद्यविद्यायुक्तस्य पुरुषस्यात्मवेदनम् स्वतो न सम्भवेद्यस्मात्ततोऽन्यः पुरुषो भवेत्। पुरुषेश्वरयोरत्र न वैलक्षण्यमण्वपि तदन्यकल्पनापार्थाज्ञानं च प्रकृतेर्गुणः। प्रकृतेर्गुणसाम्ये तु प्रकृतेर्नात्मनो गुणाः सत्त्वं रजस्तम इति स्थित्युत्पत्त्यन्तहेतवः। सत्त्वं ज्ञानं रजः कर्म तमो ज्ञानमिहोच्यते। गुणव्यतिकरः कालः स्वभावः सूत्रमेव च। पुरुषः प्रकृतिर्व्यक्तमहङ्कारो नभो निलः ज्योतिरापः क्षितिरिति तत्त्वान्युक्तानि मे नव। श्रोत्रं त्वग्दर्शनं घ्राणो जिह्वेति ज्ञानशक्तयः वाक्पाण्युपस्थपाय्वङ्घ्रिकर्माण्यङ्गोभयं मनः। शब्दस्पर्शो रसो गन्धो रूपं चेत्यर्थजातयः गत्युक्त्युत्सर्गशिल्पानि कर्मायतनसिद्धयः। सर्गादौ प्रकृतिर्ह्यस्य कार्यकारणरूपिणी सत्त्वादिभिर्गुणैर्धत्ते पुरुषो व्यक्तमीक्षते। व्यक्तादयो विकुर्वाणा धातवः पुरुषे क्षया लब्धवीर्याः सृजन्त्यण्डं संहताः प्रकृतेर्बलात्। सप्तैव धातव इति यत्रार्थाः पञ्चखादयः ज्ञानमात्मोभयाधारस्ततो देहेन्द्रियासवः। षडित्यत्रापि भूतानि पञ्चषष्ठः परः पुमान् तैर्युक्त आत्मसम्भूतैः सृष्ट्वेदं समुपाविशत्। चत्वार्येवेति तत्रापि तेज आपोन्नमात्मनः जातानि तैरिदं जातं जन्मावयविनः खलु। सङ्ख्याने सप्तदशके भूतमात्रेन्द्रियाणि च पञ्चपञ्चैकमनसा आत्मा सप्तदश स्मृतः। तद्वत् षोडशसङ्ख्यानि आत्मना मन उच्यते। भूतेन्द्रियाणि पञ्चैव मन आत्मा त्रयोदश। इति नानाप्रसङ्ख्यानं तत्त्वानां ऋषिभिः कृतम्। सर्वन्याय्यं युक्तिमत्वाद्विदुषां किमशोभनम्। थव उवाच प्रकृतिः पुरुषश्चोभौ यद्यप्यात्मविलक्षणौ अन्योन्यापाश्रयात् कृष्णदृश्यते न भिदातयोः। प्रकृतौ लक्ष्यते ह्यात्मा प्रकृतिश्च तथात्मनि। एतन्मे पुण्डरीकाक्षमहान्तं संशयं हृदि छेत्तुमर्हसि पद्मेश वचोभिस्तत्त्वनैपुणैः। त्वत्तो ज्ञानं हि जीवानां प्रमोषस्तनुशक्तितः
त्वमेव ह्यात्ममायाया गतिं वेत्थ न चापरः ममाङ्गमाया गुणमय्यनेकधा विकल्पबुद्धिं च गुणैर्विधत्ते वैकारिकस्त्रिविधोऽध्यात्ममेकमथाधिदैवमधिभूतमन्यत् दृग्रूपमर्कश्च परत्र रन्ध्रे परस्परं सिद्ध्यति न स्वतोऽसौ आत्मा यदेषामुपराम आद्यस्वयानुभूत्याखिलसिद्ध्यसिद्धिः एवं त्वगादिश्रवणादिचक्षुर्जिह्वादिनासादि च चित्तयुक्तम् योऽसौ गुणक्षोभकृतो विकारः प्रधानमूलो जगतः प्रसूतिः अहं त्रिवृन्मोहविकल्पहेतुर्वैकारिकस्तामस ऐन्द्रियश्च आत्मा परिज्ञानमयो विवादो ह्यस्तीति नास्तीति भिदार्थनिष्ठः व्यर्थोऽपि नैवोपरमेत पुंसां मत्तः परावृत्तधियां स्वलोकात् थव उवाच त्वत्तः परावृत्तधियः स्वकृतैः कर्मभिः प्रभो उच्चावचान् यथा देहान् गृह्णन्ति विसृजन्ति च तन्ममाख्याहि गोविन्द दुर्विभाव्यमनात्मभिः न ह्येतत्प्रायशो लोके विद्वांसोऽञ्चन्ति वञ्चिताः। श्रीभगवानुवाच मनः कर्ममयं नॄणामिन्द्रियैः पञ्चभिर्युतम् लोकाल्लोकं प्रयात्यन्यमात्मा तदनुवर्तते ध्यायन्मनो हि विषयान् दृष्टान् वानुश्रुतानथ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति विषयाभिनिवेशेन नात्मानं यत्स्मरेन्मनः जन्तोर्वै कस्यचिद्धेतोर्मृत्युरत्यन्तविस्मृतिः जन्मत्वात्मतया पुंसः सर्वभावेन भूरिद विषयस्वीकृतिं प्राहुर्यथा स्वप्नमनोरथः स्वप्नं मनोरथं चार्थं प्राक्तनं न स्मरत्यसौ तत्र पूर्वमिवात्मानमपूर्वं चानुपश्यति ईदृशा या स विज्ञाय त्रैविध्यं भाति वस्तुनि बहिरन्तर्भिदा हेतुर्जनो सज्जनकृद्यथा नित्यदाह्यङ्गभूतानि भवन्ति न भवन्ति च कालेनालक्ष्यवेगेन सूक्ष्मत्वात् तन्न दृश्यते यथार्चिषां स्रोतसां च फलानां वा वनस्पतेः तथैव सर्वभूतानां वयोऽवस्था च तत्कृता सोऽयं दीपोर्चिषां यद्वत् स्रोतसां तदिदं जलम् सोऽयं पुमानिति नृणां मृषा गीर्भिर्मृषायुषाम् आद्यस्वकर्मबीजेन जायते सोऽव्ययः पुमान् म्रियते चामरो भ्रान्त्या यथाग्निर्दारुसंयुतः निषेकगर्भजन्मानि बाल्यकौमारयौवनम् वयोमध्यं जरामृत्युरित्यवस्थास्तनोर्नव एतामनोरथमयीर्ह्यन्यस्योच्चावचास्तनूः गुणसङ्गादुपादत्ते क्वचित् काश्चिज्जहाति च आत्मनः पितृपुत्राभ्यामनुमेयौ भवाप्ययौ हि भूतानामभिज्ञाद्वयलक्षणौ तरोर्बीजविकाराभ्यां यो विद्वान् जन्मसंयमौ तरोर्विलक्षणो दृष्ट एवं द्रष्टा तनोः पृथक् प्रकृतेरेवमात्मानमविविच्या बुधः पुमान् तत्त्वेन स्पर्शसम्मूढः संसारं प्रतिपद्यते सत्त्वसङ्गादृशीन् देवान् रजसासुरमानुषान् तमसा भूततिर्यक्त्वं भ्रामितो याति कर्मभिः नृत्यतो गायतः पश्यन् यथैवानुकरोति तान् एवं बुद्धिगुणान् पश्यन्ननीहोऽप्यनुकार्यते यथाम्भसा प्रचलता तरवोऽपि चला इव चक्षुषा भ्राम्यमाणेन दृश्यते भ्रमतीव भू यथा मनोरथधियो विषयानुभवो मृषा स्वप्नदृष्टश्च दाशार्ह तथा संसार आत्मनः अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयान् पुंसः स्वप्नेऽप्यर्थागमो यथा
तस्मादुद्धवमा भुङ्क्ष्व विषयान् सदिन्द्रियैः आत्माग्रहणनिष्पन्नं पश्यन् वैकल्पिकं भ्रमम् क्षिप्तो वमानितो सद्भिः प्रलब्धः शापितोऽपि वा ताडितः सन्निरुद्धो वा वृत्त्या वा परिहापितः विष्ठितो मूत्रितो वाग्ञैर्बहुधैवं प्रकम्पितः श्रेयस्कामः कृच्छ्रगत आत्मनात्मानमुद्धरेत्। थव उवाच यथैवमनुबुध्येयं वदनो वदतां वर सुदुःसहमहं मन्ये आत्मन्यसदतिक्रमम् विदुषामपि विश्वात्मन् प्रकृतिर्हि बलीयसी ऋते त्वद्धर्मनिरतान् शान्तांस्ते चरणालयान्। त्रयोविंशाध्यायः। श्रीशुक उवाच स एवमाशंसित उद्धवेन भागवतमुख्येन दशार्हवर्यः सभाजयन् भृत्यवचो मुकुन्दस्तमावभाषे श्रवणीयवीर्यः बाह्यान्तर्भजनो ह्यत्र साधुर्वै दुर्जनेरितैः दुरुक्तैर्भिन्नमात्मानं यः समाधातुमीश्वरः न तथा तप्यते विद्धः पुमान् बाणैर्हिमर्मगैः यथा तुदन्ति मर्मस्था असतां परुषेशवः कथयन्ति महापुण्यमितिहासमिहोद्धव तमहं वर्णयिष्यामि निबोध सुसमाहितः केनचिद्भिक्षुणा गीतं परिभूतेन दुर्जनैः स्मरता धृतियुक्तेन विपाकन् निजकर्मणः अवन्तीषु द्विजः कश्चिदासीदाढ्यतमश्रिया वार्तावृत्तिः कदर्यस्तु कामी लुब्धोतिकोपनः ज्ञातयोतिथयस्तस्य वाङ्मात्रेणाप्यनर्चिताः शून्यावसथ आत्मापि काले कामैरनर्चितः दुःशीलस्य कदर्यस्य द्रुह्यतः पुत्रबान्धवान् दारादुहितरो भृत्या विषण्णानाचरन् प्रियम् तस्यैवं यक्षवित्तस्यच्युतस्यो भयलोकतः धर्मकामविहीनस्य चुक्रुधुः पञ्चभागिनः तदवध्यानविस्रस्तपुण्यस्कन्धस्य भूरिद अर्थोऽप्यगच्छन्निधनं बह्वायासपरिष्कृतः ज्ञातयो जगृहुः किञ्चित् किञ्चिद्दस्य व उद्धव दैवतः कालतः किञ्चित् ब्रह्मबन्धोर्नृपार्थिवात् स एवं द्रविणे नष्टे धर्मकामविवर्जितः उपेक्षितश्च स्वजनैश्चिन्तामापदुरत्ययाम् तस्यैवं ध्यायतो दीर्घमगादायुस्तपस्विनः खिद्यतो बाष्पकण्ठस्य निर्वेदः सुमहानभूत् स चाहेदमहो कष्टं वृथात्मा मे सुतापितः न धर्माय न कामाय यस्यार्थायास ईदृशः प्रायेणार्थः कदर्याणान्न सुखाय कदाचन इह चात्मोपतापाय मृतस्य नरकाय च यशो यशस्विनां शुद्धं श्लाघ्या ये गुणिनां गुणाः लोभस्वल्पोऽपि तान् हन्ति श्वित्रो रूपमिवेप्सितम् अर्थस्य साधने सिद्ध उत्कर्षे रक्षणे व्यये नाशोपभोग आयासस्त्रासश्चिन्ते भ्रमो नृणाम् स्तेयं हिंसा नृतं दम्भः कामः क्रोधस्मयो मदः भेदो वैरमविश्वासः संस्पर्धा व्यसनानि च एते पञ्चदशानर्था ह्यर्थमूला मता नृणाम् तस्मादनर्थमर्थाख्यं श्रेयोर्थी दूरतस्त्यजेत् भिद्यन्ते भ्रातरो दाराः पितरः सुहृदस्तथा एकयार्थेच्छया सद्यः सर्वे चाप्यरयः कृताः अर्थेनाल्पीयसा ह्येते संरब्धा दीप्तमन्यवः त्यजन्त्यसून् वृथा घ्नन्ति सहसोत्सृज्य सौहृदम् लब्ध्वा जन्मान्तरैः प्रार्थ्यं मानुष्यं तद्विजाग्रताम् तदनादृत्य ये सर्वं घ्नन्ति यान्त्यशुभां गतिम्
स्वर्गापवर्गयोर्द्वारं प्राप्य लोकमिमं पुमान् द्रविणे कोऽनुषज्येत मर्त्योऽनर्थस्य धामनि देवर्षिपितृभूतानि ज्ञातीनन्यांश्च भागिनः असंविभज्य चात्मानं यक्षवित्तः पतत्यधः व्यर्थयार्थे हया वित्तं प्रमत्तस्य वयोबलम् कुशलाय न सिद्ध्यन्ति जरठः किन्नु साधयेत् तस्मात् संक्लिश्यते विद्वान् व्यर्थयार्थे हया सकृत् कस्यचिन्मायया नूनं लोकोऽयं सुविमोहितः किं धनैर्धनदैर्वा किं कामैर्वा कामदैरुत मृत्युना ग्रस्यमानस्य कर्मभिर्वोत जन्मदैः नूनं मे भगवांस्तुष्टः सर्वदेवमयो हरिः येन नीतो दशामेतान्निर्वेदश्चात्मनः प्लवः सोऽहङ्कालावशेषेण शोषयिष्येऽङ्गमात्मनः अप्रमत्तोऽखिलार्थेषु यदि स्यां सिद्ध आत्मनि तत्र मामनुमोदेरन् देवास्त्रिभुवनेश्वराः मुहूर्तेन ब्रह्मलोकं खट्वाङ्गः समसाधयत् इत्यभिप्रेत्य मनसा ह्यावन्त्यो द्विजसत्तमः उन्मुच्य हृदयग्रन्थिं शान्तो भिक्षुरभून्मुनिः स चचारमहीमेतां संयतात्मेन्द्रियानलः भिक्षार्थन्नगरग्रामानसङ्गो लक्षितो विशत् तं वै प्रवयसं भिक्षुमवधूतमसज्जनाः दृप्ताः पर्यभवन् भद्रबह्वीभिः परिभूतिभिः केचित्त्रिवेणुन् जगृहुरेके पात्रङ्कमण्डलुम् पीठं चैके क्षसूत्रं च कन्थाञ्चीराणि केचन प्रदाय च पुनस्तानि दर्शितान्याददुर्मुनेः अन्नं च भैक्षसम्पन्नं भुञ्जानस्य सरित्तटे मूत्रयन्ति च पापिष्ठा निष्ठीवन्त्यस्य मूर्धनि यतवाचं वाचयन्ति ताडयन्ति न वक्ति चेत् तर्जयन्त्यपरे वाग्भिस्तेनोऽयमिति वादिनः बध्नन्ति रज्ज्वातं केचिद्बध्यतां वध्यतामिति क्षिपन्त्येकेव जानन्त एष धर्मध्वजः शठः क्षीणवृत्त इमां वृत्तिमगृहीत् स्वजनोज्झितः अहो एष महासारो धृतिमान् गिरिराडिव मौनेन साधयत्यर्थं बकवदृढनिश्चयः इत्येके विहसन्त्येनमेके दौर्वादयन्ति च तं बबन्धुर्निरुरुधुर्यथा क्रीडनकं द्विजम् एवं स भौतिकं दुःखं दैविकं दैहिकं च यत् भोक्तव्यमात्मनोदिष्टं प्राप्तं प्राप्तमबुध्यत परिभूत इमां गाथामगायत नराधमैः पातयद्भिः स्वधर्मस्थो धृतिमास्थाय सात्विकीम् भिक्षुरुवाच नायञ्जनो मे सुखदुःखहेतुर्न देवतात्माग्रहकर्मकालाः मनः परं कारणमामनन्ति संसारचक्रं परिवर्तयेद्यत् मनोगुणान् वै सृजते बलीयस्ततश्च कर्माणि विलक्षणानि शुक्लानि कृष्णान्यथ लोहितानि तेभ्यः सवर्णागतयो भवन्ति अनीहात्मा मनसः समीहितं हिरण्मयो मत्सखौ द्विचष्टे मनस्वलिङ्गं परिगृह्य कामान् जुषन्निबद्धो गुणसङ्गतोऽसौ दानं स्वधर्मो नियमो यमश्च श्रुतानि कर्माणि च सद्व्रतानि सर्वे मनो निग्रहलक्षणान्ताः परो हि योगो मनसः समाधिः समाहितं यस्य मनः प्रशान्तं दानादिभिः किं वद तस्य कृत्यम् असंयतं यस्य मनो विनश्येद्दानादिभिश्चेदपरं किमेभिः मनोवशेऽन्ये हि भवन्ति देवा मनश्च नान्यस्य वशं समेति भीमो हि देवः सहसः सहीयान्नात्याविशत्तत्स हि देवदेवः तन्दुर्जयं शत्रुमसह्यवेगमरुन्तुदन्तन्न विजित्य केचित् कुर्वन्त्यसद्विग्रहमत्र मर्त्यैर्मित्रैरुदासीनरिपुं विमूढाः
देहं मनोमात्रमिदं गृहीत्वा ममाहमित्यन्धधियो मनुष्याः येषोऽहमन्योऽयमिति भ्रमेण दुरन्तपारे तमसि भ्रमन्ति। जनोऽस्य हेतुः सुखदुःखयोश्चेत् किमात्मनश्चात्र हि भौमयोस्तत् जिह्वां क्वचित् सन्दशति स्वदद्भिस्तद्वेदनायां कतमाय कुप्येत्। दुःखस्य हेतुर्यदि देवतास्तु किमात्मनस्तत्र विकारयोस्तत् यदङ्गमङ्गेन विहन्यते क्वचित् क्रुध्येत कस्मै पुरुषस्वदेहे। आत्मा यदि स्यात् सुखदुःखहेतुः किमन्यतस्तत्र निजस्वभावः न ह्यात्मनोऽन्यद्यदि तन्मृषा स्यात् क्रुध्येत कस्मै न सुखं न दुःखम्। ग्रहानिमित्तं सुखदुःखयोश्चेत् किमात्मनोजस्य जनस्य ते वै ग्रहैर्ग्रहस्यैव भवन्ति पीडाः क्रुध्येत कस्मै पुरुषस्ततोऽन्यः। कर्मास्तु हेतुः सुखदुःखयोर्वै किमात्मनस्तद्धि जडे जडत्वे देहे स्ववित्पुरुषोऽयं सुपर्णः क्रुध्येत कस्मै न हि कर्ममूलम्। कालोऽस्तु हेतुः सुखदुःखयोश्चेत् किमात्मनस्तत्र तदात्मनोऽसौ नाग्नेर्हितापो न हिमस्य तत्स्यात् क्रुध्येत कस्मै न परस्य बोद्धुः। न केनचित् क्वापि कथञ्चनास्य द्वन्द्वोपरागः परतः परस्य यथात्मनः संसृतिरूपिणः स्यादेवं प्रबुद्धो न बिभेति भूतैः। एतां समास्थाय परात्मनिष्ठामध्यासितां पूर्वतनैर्महर्षिभिः अहं तरिष्यामि दुरन्तपारन्तमो मुकुन्दाङ्घ्निषेवयैव। निर्विद्यनष्टद्रविणो गतक्लमः प्रव्रज्यगां पर्यटमान इत्थम् निराकृतो सद्भिरपि स्वधर्मादकम्पितोऽसौ मुनिराहगाथाम्। सुखदुःखप्रदो नान्यः पुरुषस्यात्मविभ्रमः मित्रोदासीनरिपवः संसारः स्वमनस्ततः। तस्मात् सर्वात्मना तात निगृहाण मनो धिया मय्यावेशितया युक्त एतावान् योगसङ्ग्रहः। ययेतां भिक्षुणा गीतां ब्रह्मनिष्ठां समाहितः धारयन् श्रावयन् शृण्वन् द्वन्द्वैर्नैवाभिभूयते। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि साङ्ख्यं पूर्वविनिश्चितम् यद्विज्ञाय पुमान् सद्यो जह्याद्वैकल्पिकं मलम्। आसीज्ञानमथो अर्थश्चैकमेवाविकल्पितम् यदा विवेकनिपुणा आदौ कृतयुगे जनाः तन्मया फलरूपेण केवलेन विकल्पितम्। वाङ्मनोगोचरं सत्यं द्विधा समभवद्बृहत् तयोरेकतरो ह्यर्थः प्रकृतिः सोभयात्मिका। ज्ञानं त्वन्यतमो भागः पुरुषः सोऽभिधीयते तमो रजः सत्त्वमिति प्रकृतेरभवन् गुणाः मया प्रक्षोभ्यमाणायाः पुरुषानुमतेन वा। तेभ्यः समभवत्सूत्रं मत्सूत्रेण च संयुतम् ततो विकुर्वतो जातो योऽहङ्कारो विमोहकः। वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिवृत् तन्मात्रेन्द्रियमनसाङ्कारणं चिदचिन्मयः। अर्थस्तन्मात्रको जज्ञे तामसाद् इन्द्रियाणि च तैजसाद्देवता आसन्नेकादश च वैकृतात्। मया सञ्चोदिता भावाः सर्वे संहत्यकारिणः अण्डमुत्पादयामासुर्ममायतनमुत्तमम्। तस्मिन्नहं समभवमण्डे सलिलसंस्थिते मम नाभ्यामभूत्पद्मं विश्वाख्यं तत्र चात्मभूः। सोऽसृजत्तपसा युक्तो रजसा मदनुग्रहात् लोकान् सपालान् विश्वात्मा भूर्भुवस्वरिति त्रिधा। देवानामोक आसीत् स्वर्भूतानां च भुवः पदम् मर्त्यादीनां च भूर्लोकः सिद्धानां तृतयात् परम्। अधोऽसुराणां नागानां भूमेरोकोऽसृजत् प्रभुः त्रिलोक्यां गतयः सर्वाः कर्मणां त्रिगुणात्मनाम्।
योगस्य तपसश्चैव ज्ञानस्य गतयो मलाः महर्जनस्तपः सत्यं भक्तियोगस्य मद्गतिः मया कालात्मना धात्रा कर्मयुक्तमिदं जगत् गुणप्रवाह एतस्मिन्नुन्मज्जति निमज्जति अणुर्बृहत्कृशस्थूलो यो यो भावः प्रसिद्ध्यति सर्वं ह्युभयसंयुक्तं प्रकृत्या पुरुषेण च यस्तु यस्यादिरन्तश्च स वै मध्यञ्चस्तस्य तत् विकारो व्यवहारार्थो यथा तैजसपार्थिवाः यदुपादाय पूर्वस्तु भावो विकुरुते परम् आदिरन्तो यतो यस्मिंस्तत्सत्यमभिधीयते प्रकृतिर्ह्यस्योपादानमाधारः पुरुषः परः सतोऽभिव्यञ्जकः कालो ब्रह्म तत्त्रितयन्त्वहम् सर्गः प्रवर्तते तावत् पौर्वापर्येण नित्यशः महान् गुणविसर्गोऽर्थस्थित्यन्तो यावदीक्षणम् विराण्मया साध्यमानो लोककल्पविकल्पकः पञ्चत्वाया विशेषाय कल्पते भुवनैः सह अन्ये प्रलीयते मर्त्य अन्नं धानासु लीयते धाना भूमौ प्रलीयन्ते भूमिर्गन्धे प्रलीयते अप्सु प्रलीयते गन्ध आपश्च स्वगुणे रसे लीयते ज्योतिशिरसो ज्योतिरूपे प्रलीयते रूपं वायौ स च स्पर्शे लीयते सोऽपि चाम्बरे अम्बरं शब्दतन्मात्र इन्द्रियाणि स्वयोनिषु योनिर्वैकारिके सौम्य लीयते महतीश्वरे शब्दो भूतादिमप्येति भूतादिर्महति प्रभुः सलीयते महान् स्वेषु गुणेषु गुणवत्तमः ते व्यक्ते सम्प्रलीयन्ते तत्काले लीयते व्यये कालो मायामये जीवे जीव आत्मनि मय्यजे आत्मा केवल आत्मस्थो विकल्पापायलक्षणः एवमन्वीक्षमाणस्य कथं वैकल्पिको भ्रमः मनसो हृदि तिष्ठेतव्योऽम्नीवार्कोदये तमः गुणानामप्यमिश्राणां पुमान् येन यथा भवेत् तन्मे पुरुषवर्येदमुपधारय शंसतः शमोदमस्तितिक्षेक्षा तपः सत्यं दया स्मृतिः तुष्टिस्त्यागो स्पृहा श्रद्धा ह्रीः क्षमा निस्तुतिर्धृतिः काम ईहा मदस्तृष्णास्तम्भ आशीर्भिदा सुखम् मनोत्साहो यशः प्रीतिर्धार्ष्ट्यवीर्यबलोद्यमाः क्रोधो लोभो नृतं हिंसा माया दम्भो क्षमा कलिः शोकमोहौ विषादार्ती निद्राशाभीरनुद्यमः सत्त्वस्य रजसश्चैव तमसश्चानुपूर्वशः वृत्तयो वर्णितप्रायाः सन्निपातमथो शृणु सन्निपातस्त्वहमिति ममेत्युद्धवया मतिः व्यवहारः सन्निपाते मनोमात्रेन्द्रियासुभिः धर्मे चार्थे च कामे च यदासौ परिनिष्ठितः गुणानां सन्निकर्षोऽयं श्रद्धारतिधनावहः प्रवृत्तिलक्षणान्निष्ठां पुरुषो यर्हि गृहाश्रमे स्वधर्मे चानुतिष्ठेत गुणानां समितिर्हि सा पुरुषं सत्त्वसंयुक्तमनुमायाच्छमादिभिः कामादिभिरजोयुक्तं क्रोधाद्यैस्तमसावृतम् यदा भजति मां भक्त्या निरपेक्षः स्वकर्मभिः तं सत्त्वप्रकृतिं विद्यात् पुरुषं स्त्रियमेव च यदा आशिष आशास्य मां यजेत स्वकर्मभिः तं रजः प्रकृतिं विद्यात् हिंसामाशास्य तामसम् सत्त्वं रजस्तम इति गुणा जीवस्य नैव मे चित्तजायैस्तु भूतानां सज्जमानो निबध्यते यदेतरौ जयेत् सत्त्वं भास्वरं विशदं शिवम् तदा सुखेन युज्येत धर्मज्ञानादिभिः पुमान् यदा जयेत्तमः सत्त्वे रजः सङ्गभिदाचलम्
तदा दुःखेन युज्येत कर्मणा यशसा श्रिया। यदा जयेद्रजः सत्त्वे तमो मूढो ह्ययञ्जनः युज्यते शोकमोहाभ्यान्निद्रया हिंसयाशया। यदा चित्तं प्रसीदेत इन्द्रियाणां च निर्वृतिः देहे भयं मनोसङ्गं तत्सत्त्वं विद्धि मत्पदम्। विकुर्वन् क्रियया चाधीरनिवृत्तिश्च चेतसः गात्रा स्वास्थ्यं मनोभ्रान्तं व्रज एतैर्निशामय। सीदच्चितं विलीयेत चेतसो ग्रहणे क्षमम् मनो नष्टं तमोग्लानिस्तमस्तदुपधारय। एधमाने गुणे सत्त्वे देवानां बलमेधते असुराणां च रजसि तमस्युद्धवरक्षसाम्। सत्त्वाज्जागरणं विद्याद्रजसा स्वप्नमादिशेत् प्रस्वापन् तमसा जन्तोस्तुरीयन्त्रिष्वसङ्गतम्। उपर्युपरि गच्छन्ति सत्त्वेन ब्रह्मणो जनाः तमसा अधोध आमुख्याद्रजसान्तरचारिणः। सत्त्वे प्रलीनाः स्वर्यान्ति नरलोकं रजोलयाः तमोलयास्तु निरयं यान्ति मामेव निर्गुणाः। मदर्पणं निष्फलं वा सात्विकं निजकर्म तत् राजसं फलसङ्कल्पं हिंसाप्रायादितामसम्। कैवल्यं सात्विकं ज्ञानं कर्मनिष्ठं तु राजसं प्राकृतं तामसं ज्ञानं मन्निष्ठं निर्गुणं स्मृतम्। वनं तु सात्विको वासो ग्रामो राजस उच्यते तामसं द्यूतसदनं मन्निकेतं तु निर्गुणम्। सात्विकः कारको सङ्गी रागान्धो राजसस्मृतः तामसस्मृतिविभ्रष्टो निर्गुणो मदपाश्रयः। सात्विक्याध्यात्मिकी श्रद्धा कर्मश्रद्धा तु राजसी तामस्य धर्मे या श्रद्धा मत्सेवायान्तु निर्गुणा। पथ्यं युक्तमनायस्तमाहार्यं सात्विकं स्मृतम् राजसञ्चेन्द्रियप्रेष्ठं तामसं चार्तिदाशुचि। सात्विकं सुखमात्मोत्थं विषयोत्थं तु राजसं तामसं मोहदैन्योत्थं निर्गुणं मदपाश्रयम्। द्रव्यं देशः फलं कालो ज्ञानं कर्म च कारकः श्रद्धावस्था कृतिर्निष्ठा त्रैगुण्याः सर्व एव हि। सर्वे गुणमया भावा पुरुषा व्यक्तनिष्ठिताः दृष्टं श्रुतमनुध्यायेद्बुद्ध्या वा पुरुषर्षभ। एताः संसृतयः पुंसां गुणकर्मनिबन्धनाः येनेमे निर्जिताः सौम्यगुणा जीवेन चित्तजाः। भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते सत्त्वं चाभिजयेत्युक्तो नैरपेक्ष्येण शान्तधीः। सम्पद्यते गुणैर्मुक्तो जीवन् जीवो विहाय माम्। तस्माद्देहमिमं लब्ध्वा ज्ञानविज्ञानसम्भवम् मयैव ब्रह्मणा पूर्णो न बहिर्नान्तरश्चरेत्। मल्लक्षणमिमं कायं लब्ध्वा मद्धर्ममास्थितः आनन्दं परमात्मानमात्मस्थं समुपैति माम्। गुणमय्या जीवयोन्या विमुक्तो ज्ञाननिष्ठया गुणेषु मायामात्रेषु दृश्यमानेष्ववस्तुतः। वर्तमानोऽपि न पुमान् युज्यते वस्तुभिर्गुणैः सङ्गं न कुर्यादसतां शिष्णोदरतृपां क्वचित्। तस्यानुगस्तमस्यन्धे पतत्यन्धानुगोन्धवत्। ऐलः सम्राडिमां गाथामगायत बृहच्छ्रवाः उर्वशी विरहान्मुह्यन्निर्विण्णः शोकसंयुतः। त्यक्त्वात्मानं व्रजन्तीं तान्नग्न उन्मत्तवन्नृपः विलपन्नन्वगाज्जाये घोरे तिष्ठेति विक्लवः। कामानतृप्तो नुजुषन् क्षुल्लकान् वर्षयामिनीः न वेदगणनां यान्तीमुर्वश्याकृष्टचेतनः। ऐल उवाच अहो मे मोहविस्तारः कामकश्मलचेतसः
देव्या गृहीतकण्ठस्य नायुः खण्डा अनुस्मृताः नाहं वेदाभिनिर्मुक्तः सूर्येणाभ्युदितो मृषा मुषितो वर्षपूगानां बताः निगतान्युत अहो मे आत्मसम्मोहयेनात्मा योषिता हृतः क्रीडामृगश्चक्रवर्ती नरदेवशिखामणिः सपरिच्छदमात्मानं हित्वा तृणमिवेश्वरम् यान्तीं स्त्रियं चान्वगमन्नग्न उन्मत्तवद्रुदन् कुतस्तस्यानुभावः स्यात्तेज ईशित्वमेव वा योऽन्वगच्छं स्त्रियं यान्तीं स्मरबाणविताडितः किं विद्यया किं तपसा किं त्यागेन श्रुतेन वा किं विविक्तेन मौनेन स्त्रीभिर्यस्य मनोहृतम् स्वार्थस्या कोविदन्धिं मां मूर्खं पण्डितमानिनं योऽहमीश्वरतां प्राप्य स्त्रीभिर्गोखरवज्जितः सेवतो वर्षपूगान्मे उर्वश्या अधरासवम् न तृप्त आत्मभूः कामो वह्निराहुतिभिर्यथा पुंश्चल्यापहृतं चित्तं कोऽन्वन्यो मोचितुं प्रभुः आत्मा रामेश्वरमृते भगवन्तमधोक्षजम् बोधितस्यापि देव्या मे सूक्तवाक्येन दुर्मतेः मनोगतो महामोहो नापयात्यजितात्मनः किन्वेतयाम एकान्ते रज्ज्वां वै सर्पचेतसः द्रष्टुः स्वरूपा विदुषो योऽहं यदजितेन्द्रियः क्वायं मलीमसः कायो दौर्गन्ध्याद्यात्मको शुचिः क्व गुणाः सौमनस्याद्या ह्यध्यासो विद्यया कृतः पित्रोः किं स्विन्नु भार्याया स्वामिनोऽग्नेष्वगृध्रयोः किमात्मनः किं सुहृदामिति यो नावसीयते तस्मिन् कलेवरे मेध्ये तुच्छनिष्ठे विषज्यते अहो सुभद्रं सुनसं सुस्मितं च मुखं स्त्रियः त्वं मां सरुधिरस्नायुमेदो मज्जास्थिसंहतौ विण्मूत्रपूये रमतां कृमीणां कियदन्तरम् अथापि नो विषज्येतस्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान्मनः क्षुभ्यति नान्यदा अदृष्टादश्रुताद्भावान्न भाव उपजायते असंप्रयुञ्जतः प्राणान् शाम्यति स्तिमितं मनः तस्मात्सङ्गो न कर्तव्यस्त्रीषु स्त्रैणेषु चेन्द्रियैः विदुषाञ्चाप्यविश्रभ्यः षड्वर्गः किमु मादृशाम् श्रीभगवानुवाच एवं प्रगायन् नृपदेवदेवः स उर्वशी लोकमथो विहाय आत्मानमात्मन्यवगम्य मां वै उपारमज्ञानविधूतमोहः ततो दुःसङ्गमुत्सृज्य सत्सु सज्जेत बुद्धिमान् सन्त एवास्य छिन्दन्ति मनोव्यासङ्गमुक्तिभिः सन्तो नपेक्षामच्चित्ताः प्रशान्ताः समदर्शनाः निर्ममा निरहङ्कारा निर्द्वन्द्वा निष्परिग्रहाः तेषु नित्यं महाभागमहाभागेषु मत्कथाः सम्भवन्ति हितानॄणां जुषतां प्रपुनन्त्यघम् ता ये शृण्वन्ति गायन्ति ह्यनुमोदन्ति चादृताः मत्परा श्रद्धधानाश्च भक्तिं विन्दन्ति ते मयि भक्तिं लब्धवतः साधो किमन्यदवशिष्यते मय्यनन्तगुणे ब्रह्मण्यानन्दानुभवात्मनि यथोपाश्रयमाणस्य भगवन्तं विभावसुं शीतं भयन्तमो व्येति साधुं संसेवतस्तथा निमज्जोन्मज्जतां घोरे भवाब्धौ ते परायणम् सन्तो ब्रह्मविदः शान्ता नौर्दृढे वाप्सु मज्जताम् अन्नं हि प्राणिनां प्राण आर्तानां शरणं त्वहम् धर्मो वित्तनृणां प्रेत्य सन्तोतो बिभ्यतोरणम् सन्तो दिशन्ति चक्षूंषि बहिरर्कः समुत्थितः देवता बान्धवाः सन्तः पिता माताहमेव च
चेतसेलासुतोऽप्येवमुर्वश्यालोकनिःस्पृहः मुक्तसङ्गो महीमेतामात्मा रामश्चचारः। थव उवाच क्रियायोगं समाचक्ष्व भवदाराधनं प्रभो येन त्वां ये यथार्चन्ति सात्वताः सात्वतर्षभ एतद्वदन्ति मुनयो मुहुर्निःश्रेयसन्दृणाम् नारदो भगवान् व्यास आचार्योऽङ्गिरसः सुतः निःसृतन्ते मुखाम्भोजाद्यदाह भगवानजः पुत्रेभ्यो भृगुमुखेभ्यो देव्यै च भगवान् भवः एतद्वै सर्ववर्णानामाश्रमाणां च सम्मतम् श्रेयसामुत्तमं मन्ये स्त्रीशूद्राणां च मानद एतत्कमलपत्राक्षकर्मबन्धविमोचनम् भक्ताय चानुरक्ताय ब्रूहि विश्वेश्वरेश्वर। श्रीभगवानुवाच न ह्यन्तोऽनन्तपारस्य कर्मकाण्डस्य चोद्धव संक्षिप्तं वर्णयिष्यामि यथावदनुपूर्वशः वैदिकस्तान्त्रिको मिश्र इति मे त्रिविधो मखः त्रयाणामीप्सितेनैव विधिना मां समाचरेत् यथा स्वनिगमेनोक्तं द्विजत्वं प्राप्य पूरुषः यथा यजेत मां भक्त्या श्रद्धया तन्निबोध मे अर्चायां स्थण्डिलेऽग्नौ वा सूर्येऽप्सु हृदि वा द्विजे द्रव्येण भक्तियुक्तोर्चेत् स्वगुरुं माममायया पूर्वं स्नानं प्रकुर्वीत धौतदन्तोऽङ्गशुद्धये उभयैरपि च स्नानं मन्त्रैर्मृद्ग्रहणादिभिः सन्ध्योपास्त्यादिकर्माणि वेदतन्त्रोदितानि मे पूजान्तैः कल्पयेत् सम्यक् सङ्कल्पः कर्म पावनः शैली दारुमयी लौहीलेप्यालेख्या च सैकती मनोमयी मणिमयी प्रतिमाष्टविधा स्मृता चलाचलेति द्विविधा प्रतिमा जीवमन्दिरम् उद्वासावाहनेनस्तस्थिरायामुद्धवार्चने अस्थिरायां विकल्पः स्यात् स्थण्डिले तु भवेद्वयम् स्नपनं तु विलेप्यायामन्यत्र परिमार्जनम् द्रव्यैः प्रसिद्धैर्मद्यागः प्रतिमादिष्वमायिनः भक्त्या चैव यथा लब्धैर्हृदि भावेन चैव हि स्नानालङ्करणं प्रेष्ठमर्चायामेव तूद्धव स्थण्डिले तत्त्वविन्यासो वह्नावाज्यप्लुतं हविः सूर्ये चाभ्यर्हणं प्रेष्ठं सलिले सलिलादिभिः श्रद्धयोपहृतं श्रेष्ठं भक्तेन मम वार्यपि गन्धो धूपः सुमनसो दीपोन्नाद्यं च किं पुनः शुचिः सम्भृतसंभारः प्राग्दर्भैः कल्पितासनः आसीनः प्रागुदग्वार्चेदर्चायान्त्वथ सम्मुखः कृतन्यासो मदर्चां च पाणिनाभिमृजेद्बुधः कलशं प्रोक्षणीयं च यथावदुपसादयेद् तदद्भिर्देवयजनं द्रव्याण्यात्मानमेव च प्रोक्ष्यपात्राणि त्रीण्यद्भिस्तैस्तैर्द्रव्यैश्च सादयेत् पाद्यार्घ्याचमनीयार्थं त्रीणि पात्राणि देशिकः हृदा शीर्ष्णाथ शिखया गायत्र्या वाभिमन्त्रयेत् पिण्डे वाय्वग्निसंशुद्धे हृत्पद्मस्थां परां मम अण्वीं जीवकलां ध्यायेन्नादान्ते सिद्धभाविताम् तयात्मभूतया पिण्डे व्याप्ते सम्पद्यतन्मयः आवाह्यार्चादिषु स्थाप्यन्यस्ताङ्गं मां प्रपूजयेत् पाद्योपस्पर्शनार्घ्यादीनुपचारान् प्रकल्पयेत् धर्मादिभिश्च नवभिः कल्पयित्वासनं मम पद्ममष्टदलं तत्र कर्णिकाकेसरोज्ज्वलम् उभाभ्यां वेदतन्त्राभ्यां मह्यन्तु भयसिद्धये सुदर्शनं पाञ्चजन्यं गदासीषु धनुर्हलान् मुसलं कौस्तुभं मालां श्रीवत्सं चानुपूजयेत्
नन्दं सुनन्दं गरुडं प्रचण्डं चण्डमेव च महाबलं बलं चैव कुमुदं कुमुदे क्षणम् दुर्गां विनायकं व्यासं विश्वक्सेनं गुरून् सुरान् स्वे स्वे स्थाने त्वभिमुखान् पूजयेत् प्रोक्षणादिभिः चन्दनोशीरकर्पूरकुङ्कुमा गुरुवासितैः सलिलैः स्नापयेन्मन्त्रैर्नित्यदा विभवे सती स्वस्य घर्मानुवाकेन महापुरुषविद्यया पौरुषेणापि सूक्तेन धामनीरजनादिभिः वस्त्रोपवीताभरणपत्रस्रग्गन्धलेपनैः अलङ्कुर्वीत सप्रेम मद्भक्तो मां यथोचितैः पाद्यमाचमनीयं च गन्धं सुमनसोज्ज्वलम् धूपदीपोपहार्याणि दद्यान्मे श्रद्धयार्चकः गुडपायससर्पींषि षष्कुल्यापूपमोदकान् सम्यावन्दधिसूपांश्च नैवेद्यं सति कल्पयेत् अभ्यङ्गोन्मर्दनादर्शदन्तधावाभिषेचनम् अन्नादिनृत्यगीतादिपर्वणि स्युस्तथान्वहम् विधिना विहिते कुण्डे मेखलावर्तवेदिभिः अग्निमाधाय परितः समूहेत्पाणिनोदितम् परिस्तीर्याथ पर्युक्षेदन्वाधाय यथाविधि प्रोक्षणीयानि द्रव्याणि प्रोक्ष्याग्नावावहेतमाम् तप्तजाम्बूनदप्रख्यं शङ्खचक्रगदाम्बुजैः लसच्चतुर्भुजं शान्तं पद्मकिञ्जल्कवाससम् स्फुरत्किरीटकटकटिसूत्रवराङ्गदम् श्रीवत्सवक्षसं भ्राजत्कौस्तुभं वनमालिनम् ध्यायन्नभ्यर्च्य दारूणि हविषाभियुतानि च प्रास्याज्यभागावाघार्य दत्त्वा चाज्यप्लुतं हविः जुहुयान्मूलमन्त्रेण षोडशार्चाविधानतः धर्मादिभ्यो यथा न्यायं मन्त्रैः स्विष्टकृतं बुधः अभ्यर्च्याग्निन्नमस्कृत्य पार्षदेभ्यो बलिं हरेत् मूलमन्त्रं जपेत् ब्रह्मस्मरन्नारायणात्मकम् दत्त्वा च मनमुच्छेषं विश्वक्सेनाय कल्पयेत् मुखवासं सुरभिमत्ताम्बूलाद्यमथार्हयेत् उपगायन् गृणन् नृत्यन् कर्माण्यभिनयन् मम मत्कथा श्रावयन् शृण्वन् मुहूर्तक्षणिको भवेत् स्तवैरुच्चावचैः श्रौतैः पौराणैः प्राकृतैरपि स्तुत्वा प्रसीद भगवन्निति वन्देत दण्डवत् शिरोमत्पादयोः कृत्वा बाहुभ्यां च परस्परम् प्रपन्नं पाहि मामीश भीतं मृत्युग्रहार्णवात् ततः शेषां मया दत्तां शिरस्याधाय सादरम् उद्वासयेच्चेदुद्वास्यं ज्योतिर्ज्योतिषि तत्पुनः अर्चादिषु यथा यत्र श्रद्धामान् तत्र चार्चयेत् सर्वभूतेष्वात्मनि च सर्वात्माहमवस्थितः एवं क्रियायोगपथैः पुमान् वैदिकतान्त्रिकैः अर्चानुभावतः सिद्धिं मत्तो विन्दत्यभिप्सिताम् मदर्चां सम्प्रतिष्ठाप्य मन्दिरं कारयेद्दृढम् पुष्पोद्यानानि रम्याणि पूजां तत्रोत्सवाश्रिताम् पूजादीनां प्रवाहार्थे महापर्वसु चान्वहम् क्षेत्रापणपुरग्रामान् दत्त्वा मत्सार्ष्टितामियात् प्रतिष्ठया सार्वभौमं सद्मना भुवनत्रयम् पूजादिना ब्रह्मलोकं त्रिभिर्मत्साम्यतामियात् मामेव नैरपेक्ष्येण भक्तियोगेन विन्दति स भक्तियोगं लभते एवं यः पूजयेत माम् यस्वदत्तां परैर्दत्तां हरेत सुरविप्रयोः वृत्तिं स जायते विड्भुग्वर्षाणामयुतायुतम् कर्तुश्च सारथेर्हेतोरनुमोदितुरेव च कर्मणां भागिनः प्रेत्य भूयो भूयसि तत्फलम्। श्रीभगवानुवाच
परस्वभावकर्माणि न प्रशंसेन्न गर्हयेत्। विश्वमेकात्मकं पश्यन् प्रकृत्या पुरुषेण च परस्वभावकर्माणि यः प्रशंसति निन्दति स आशुभ्रंशते स्थानादसत्याभिनिवेशतः। तैजसे निद्रयापन्ने पिण्डस्थो नष्टचेतनः मायां प्राप्नोति मृत्युं वा तद्धि नानार्थदं मनः। किं भद्रं किमभद्रं वा द्वैतस्यावस्तुनः कियत् वाचोदितं तदनृतं मनसा ध्यातमेव च। छाया प्रत्युदकाभासा ह्यसन्तोऽप्यर्थकारिणः एवं देहादयो भावा यच्छन्त्या मृत्युतो भयम्। आत्मैव तदिदं विश्वं सृज्यते सृजति प्रभुः त्रायते त्राति विश्वात्मा ह्रियते हरतीश्वरः। तस्मान्न ह्यात्मनो मुष्मादन्यो भावो निरूपितः अनिरूपिते यन्त्रिविधा निर्मूला मतिरात्मनि। इदं गुणमयं विद्धि त्रिविधं मायया कृतम् एतद्विद्वान् मदुदितं ज्ञानविज्ञाननैपुणः न निन्दति न च स्तौति लोके चरति सूर्यवत्। प्रत्यक्षेणानुमानेन निगमेनात्मसंविदा आद्यन्तवदस ज्ञात्वा निस्सङ्गो विचरेदिह। थव उवाच नैवात्मनो न देहस्य संसृतिर्द्रष्टृदृश्ययोः अनात्मस्वदृशोरीशकस्येयमुपलभ्यते। आत्माव्ययो गुणः शुद्धः स्वयं ज्योतिरनावृतः अग्निवद्दारुवदपि देहः कस्येति संसृतिः। श्रीभगवानुवाच यावद्देहेन्द्रियप्राणैरात्मनः सन्निकर्षणम् संसारः फलवांस्तावदपार्थोऽप्यविवेकिनः। अर्थेऽप्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनर्थागमो यथा। यथा ह्यप्रतिबुद्धस्य प्रस्वापो बह्वनर्थकृत् स एव प्रतिबुद्धस्य न वै मोहाय कल्पते। शोकहर्षभयक्रोधलोभमोहस्पृहादयः अहङ्कारस्य दृश्यन्ते जन्म मृत्युश्च नात्मनः। देहेन्द्रियप्राणमनोभिमानो जीवोऽन्तरात्मा गुणकर्ममूर्तिः। सूत्रं महानित्युरुदेहगीतः संसाराधावति कालतन्त्रः। अमूलमेतद्बहुरूपरूपं मनोवचः प्राणशरीरकर्म। ज्ञानासिनोपासनयाशितेन छित्त्वा मुनिर्गां विचरत्यतृष्णः। ज्ञानं विवेको निगमस्तपश्च प्रत्यक्षमैतिह्यमथानुमानम्। आद्यन्तयोरस्य यदेव केवलं कालश्च हेतुश्च तदेव मध्ये। यथा हिरण्यं स्वकृतं पुरस्तात् पश्चाच्च सर्वस्य हिरण्मयस्य तदेव मध्ये व्यवहार्यमाणं नानापदेशैरहमस्य तद्वत्। विज्ञानमेतत्त्रिपदस्थमङ्गगुणत्रयं कारणकार्यकर्तृ समन्वयेन व्यतिरेकतश्च येनैव तुर्येण तदेव सत्यम्। न यत्पुरस्तादुत यन्न पश्चान्मध्ये च तन्न व्यपदेशमात्रम्। भूतं प्रसिद्धं च परेण यद्यत्तदेव सत् स्यादिति मे मनीषा। अविद्यमानोऽप्यवभासते यो वैकारिको राजससर्ग एषः। ब्रह्मस्वयं ज्योतिरतो विभाति ब्रह्मेन्द्रियार्थात्मविकारचित्रम्। एवं स्फुटं ब्रह्म विविच्य हेतुभिः परापवादेन विवेकबुद्ध्या छित्त्वात्मसन्देहमुपारमेतस्वानन्दतुष्टोऽखिलकामुकेभ्यः। नात्मा वपुः पार्थिवमिन्द्रियाणि देवाह्यसुर्वायुजलं हुताशः। मनोन्नमात्रं धिषणा च सत्त्वमहङ्कृतिः खङ्कृतिरर्थसाम्यम्। समाहितैः कः करणैर्गुणात्मभिर्गुणो भवेत् तत्सु विविक्तधाम्नः। विक्षिप्यमाणैरुदकिन्नु दूषणं घनैरुपेतैर्विगतैरवेः किम्। यथा नभो वाय्वनलाम्बुभूगुणैर्गतागतैर्वा त्रिगुणैर्न सज्जते।
तथाक्षरं सत्वरजस्तमोमलैरसङ्गतं संसृतिहेतुभिः परम् तथापि सङ्गः परिवर्जनीयो गुणेषु माया रचितेषु तावत् मद्भक्तियोगेन दृढेन यावद्रजो निरस्येत तमः कषायम् यथा मयोऽसाधुचिकित्सितो नृणां पुनः पुनः सन्तुदति प्ररोहन् एवं मनोपक्वकषायकर्म कुयोगिनं विध्यति सर्वसङ्गम् कुयोगिनो ये विहता ह्यन्तरायैर्मनुष्यभूतैस्त्रिदशोपसृष्टैः ते प्राक्तनाभ्यासबलेन भूयो युञ्जन्ति योगं न तु कर्मतन्त्रम् करोति कर्म क्रियते च जन्तुः केनाप्यसौ चोदित आनिपातात् न तत्र विद्वान् प्रकृतौ स्थितोऽपि निवृत्ततृष्णः स्वसुखानुभूत्या तिष्ठन्तमासीनमुत व्रजन्तं शयानमुद्यन्तमदन्तमन्नम् स्वभावमन्यत् किमपीहमानमात्मानमात्मस्थमतिर्न वेद यदि स्म पश्यत्य सदिन्द्रियार्थं नानानुमानेन विरुद्धमन्यत् न मन्यते वस्तुतया मनीषी स्वप्नं यथोत्थाय तिरोदधानम् पूर्वं गृहीतं गुणकर्मचित्रमज्ञानमात्मन्यविविक्तमङ्ग निवर्तते तत्पुनरीक्षयैव न गृह्यते नापि विसृज्य आत्मा यथा हि भानोरुदयो नृचक्षुषान्तमो निहन्यान्न तु संविधत्ते एवं समीक्षा निपुणा सती मे हन्यात्तमिस्रं पुरुषस्य बुद्धेः एष स्वयं ज्योतिरजो प्रमेयो महानुभूतिः सकलानुभूतिः एको द्वितीयो वचसां विरामो येनेरिता वाग्रचनाश्चरन्ति एतावानात्मसम्मोहो यद्विकल्पस्तु केवले आत्मामृते स्वमात्मानमचलं यन्न पश्यति यन्नामाकृतिभिर्ग्राह्यं पञ्चवर्णमबाधितम् व्यर्थो नाप्यर्थवादो यन्द्वयं विन्दन्ति सूरयः योगिनोपक्वयोगस्य युञ्जतः काल उत्थितैः उपसर्गैर्विहन्येत तत्रायं विहितो विधिः योगधारणया कांश्चिदासनैर्धारणान्वितैः तपोमन्त्रौषधैः कांश्चिदुपसर्गान् विनिर्दहेत् कांश्चिन्ममानुध्यानेन नाम संकीर्तनादिभिः योगेश्वरानुवृत्त्या वा हन्यादशुभदांशुभैः केचिद्देहमिमं धार्यं सुकल्पं वयसि स्थितम् विधाय विविधोपायैरथ युञ्जन्ति सिद्धये इह वर्षशताशीत्या तदायासो ह्यपार्थकः अन्तवत्वाच्छरीरस्य फलस्येव वनस्पतेः योगन्निषेवतो नित्यं कायश्चेत्कल्पतामि यात् तच्छ्रद्दध्यान्नमतिमान् योगमुत्सृज्य मत्परः योगचर्यामिमां योगी विचरन् मदपाश्रयः नान्तरायैर्विहन्येत निःस्पृहः स्वसुखानुभूः थव उवाच सुदुश्चरामिमां मन्ये योगचर्यामनात्मनः यथाञ्जसा पुमान् सिद्ध्येत्तन्मे ब्रूह्यञ्जसाच्युत प्रायशः पुण्डरीकाक्ष युञ्जतो योगिनो मनः विषीदत्यसमाधानान् मौनसंयमकर्षितम् अथोत आनन्ददुघं पदाम्बुजं हंसाश्रयेरन्नरविन्दलोचना सुखं च विश्वेश्वरयोगकर्मभिस्त्वन्माययामी विहता न मानिनः किञ्चित्रमच्युत तवैतदशेषबन्धोर्दासेष्वनन्यशरणेषु यदात्मदस्त्वं यो रोचयश्च पशुपैः स्वयमीश्वराणां श्रीमत्किरीटमणिघट्टितपादपीठः तन्त्वाखिलात्मदयितेश्वरमाश्रितानां सर्वार्थदं सुकृतविद्विसृजेत को नु को वा भजेत् किमपि विस्मृतचित्तवृत्तिः किं वा न वेद तव पादरजोऽमृताम्भः नैवोपयान्त्यपचितिं कवयस्तवेष ब्रह्मादयोऽपि न तमूर्ध्व सदा स्मरन्तः योऽन्तर्बहिस्तनुभृतामशुभं विधुन्वन्नाचार्यचैत्यवपुषा स्वगतिं व्यनङ्क्षी श्रीशुक उवाच
इत्युद्धवेनात्यनुरक्तचेतसा पृष्टो जगत्क्रीडनकः स्वशक्तिभिः गृहीतमूर्तित्रय ईश्वरेश्वरो जगादसप्रेम मनोहरस्मितः। श्रीभगवानुवाच हन्तते वर्णयिष्यामि मम धर्मान् सुमङ्गलान् यान् शुद्धानाचरन्मर्त्यो मृत्युञ्जयति दुर्जयम् कुर्यात् सर्वाणि कर्माणि मदर्थं शनकैः स्मरन् मय्यर्पितमनश्चित्तो मद्धर्मात्ममनोरतिः देशान् पुण्यान् संश्रयेत मद्भक्तैः साधुभिः श्रितान् देवासुरमनुष्येषु मद्भक्ताचरितानि च पृथक् सत्रेण वा मह्यं मम यात्रामहोत्सवम् कारयेन्नृत्यगीताद्यैर्महाराजविभूतिभिः मामेव सर्वभूतेषु बहिरन्तरवस्थितम् ईक्षेतात्मनि चात्मानं यथा खममलाशयः इति सर्वाणि भूतानि मद्भावेन महाद्युते सभाजयेन्मन्यमानो ज्ञानं केवलमाश्रयन् ब्राह्मणे पुल्कसेस्तेने ब्रह्मण्यर्के स्फुलिङ्गके अक्रूरे क्रूरके चैव समदृक्पण्डितो मतः नरेष्वभीक्ष्णं मद्भावः पुंसो भावयतो चिरात् स्याद्वा मायातिरस्कारं साहङ्कारापि याति हि विसृज्य स्वयमात्मस्थान् दृश्यव्रीडां च दैहिकीम् प्रणमेद्दण्डवद्भूमा वाश्वचण्डालगोखरम् यावत् सर्वेषु भूतेषु मद्भावो नोपयुज्यते तावदेव मुपासीत वाङ्मनः कायवृत्तिभिः सर्वं ब्रह्मात्मकं तस्य विद्ययात्ममनीषया परिपश्यन्ति च परं परमात्मानमच्युतम् अयं हि सर्वकल्पानां सध्रीचीनो मतो मम मद्भावः सर्वभूतेषु मनोवाक्कायकर्मभिः न ह्यङ्गोपक्रमे ध्वंसो न धूरस्योद्धवाण्वपि मया व्यवसितं संयन्निर्गुणत्वादनाशिषः यो यो परो मनोधर्मः कल्पते निष्फलायते तदायासो निरर्थः स्यान्न यादेरिव सत्तमा एषा बुद्धिमतां बुद्धिर्मनीषा च मनीषिणाम् यत्सत्यमनृतेनेह मामृतम् एष ते भिहितः कृत्स्नो ब्रह्मवादस्य सङ्ग्रहः समासव्यासविधिना देवानामपि दुर्गमः अभीक्ष्णशस्ते गदितं ज्ञानं विस्पष्टयुक्तिमत् एतद्विज्ञाय मुच्येत पुरुषो नष्टसंशयः सुविविक्तं तव प्रश्नं मयोक्तमपि धारयन् सनातनं ब्रह्मगुह्यं परब्रह्माधिगच्छति य एतन्मम भक्तेषु सम्प्रदद्यात् सुपुष्कलम् तस्याहं ब्रह्मदायस्य ददाम्यात्मानमात्मना य एतत्समधीयीत पवित्रं परमं शुचि स पूयेताहरहर्मां ज्ञानदीपेन दर्शयन् य एतच्छ्रद्धया नित्यमव्यग्रं शृणुयान्नरः मयि भक्तिं परां कुर्वन् कर्मभिर्न स बध्यते अप्युद्धवत्वया ब्रह्मसखे समुपधारितम् अपि ते विगतो मोहः शोकश्चासौ मनोभवः नैतत्त्वया दाम्भिकाय नास्तिकाय शठाय च अशुश्रूषोरभक्ताय दुर्विनीताय दीयताम् एतैर्दोषैर्विहीनाय ब्रह्मण्याय प्रियाय च साधवेषु च ये ब्रूयाद्भक्तिः स्याच्छूद्रयोषिताम् नैतद्विज्ञाय जिज्ञासोर्ज्ञातव्यमवशिष्यते पीत्वा पीयूषममृतं पातव्यन्नावशिष्यते ज्ञाने कर्मणि योगे च वार्तायान् दण्डधारणे यावानर्थो नृणान्ताततावान्मोहश्चतुर्विधः मर्त्यो यदा त्यक्तसमस्तकर्मा निवेशितात्मा च चिकीर्षितो मे
तदामृतत्वं प्रतिपद्यमानो मयात्मभूयाय च कल्पतेऽसौ। श्रीशुक उवाच स एव मादर्शितयोगमार्गस्तदोत्तमश्लोकवचो निशम्य बद्धाञ्जलिः प्रीत्युपरुद्धकण्ठो न किञ्चिदूचे श्रुपरिप्लुताक्षः। विष्टभ्यचित्तं प्रणयेन पूर्णं धैर्येण राजन् बहुमन्यमानः कृताञ्जलिः प्राह यदुप्रवीरं शीर्ष्णा स्पृशंस्तच्चरणारविन्दम्। थव उवाच विद्रावितो मोहमयोऽन्धकारो य आश्रितो मे तव सन्निधानात् विभावसोः किन्नु समीपगस्य शीतं तमोभिप्रभवत्यजाद्य। प्रवर्धिता मे भवतानुकम्पिता दत्तो हि विज्ञानमयः प्रदीपः हित्वा कृतज्ञस्तव पादमूलं कोऽज्ञः समीयाच्छरणं त्वदन्यम्। वृक्नश्च मे सुदृढस्नेहपाशोदाशार्हवृष्ण्यन्धकसात्वतेषु प्रसारितसृष्टिविवृद्धये त्वया स्वमायया ह्यात्मसुबोधहेतिना। नमोऽस्तु ते महायोगिन् प्रपन्नमनुषाधिमाम् यथा त्वच्चरणाम्भोजे रतिः स्यादनपायिनी। श्रीभगवानुवाच गच्छोद्धवमयादिष्टो बदर्याख्यं मदाश्रमम् तत्र मत्पादतीर्थोदैः स्नानोपस्पर्शनैः शुचिः। ईक्षयालकनन्दाया विधूताशेषकल्मषः वसानो वल्कलान्यङ्गवन्यभुक्सुखनिःस्पृहः। तितिक्षुर्द्वन्द्वमात्राणां सुशीलः संयतेन्द्रियः शान्तः समाहितधिया ज्ञानविज्ञानसंयुतः। मत्तोऽनुशिक्षितं यत्ते विविक्तमनुभावयन् मय्यावेशितवाक्चित्तो मद्धर्मनिरतो भव। अतिव्रजगतिस्तिस्रो मामेष्यसि ततः परम्। श्रीशुक उवाच स एव मुक्तो हरिमेधसोद्धवः प्रदक्षिणं तं परिवृत्य पादयोः शिरोनिधायाश्रुकलाभिराद्रधीः सिञ्चन् पदद्वन्द्वमथोऽनुचक्रमे। सुदुस्त्यजस्नेहवियोगकातरो न शक्नुवंस्तं परिहर्तुमातुरः कृच्छ्रं ययौ मूर्धनि भर्तृपादुके बिभ्रन्नमस्कृत्य ययौ पुनः पुनः। ततस्तमन्तरहृदि सन्निवेश्य गतो महाभागवतो विशालाम् यथोपदिष्टं जगदेकबन्धुना तपः समास्थाय हरेरगाद्गतिम्। यदेतदानन्दसमुद्रसम्भृतं ज्ञानामृतं भागवताय भाषितम् कृष्णेन योगेश्वरसेविताङ्घ्रिणा सच्छ्रद्धया सेव्य जगद्विमुच्यते। भवभयमपहन्तुं ज्ञानविज्ञानसारन्निगमकुमुददभ्रं भृङ्गवद्वेद्यसारम् अमृतमुदधिकल्पं पाययन् भृत्यवर्गान् पुरुषऋषभमाद्यं विष्णुसंज्ञन्नतोऽस्मि। राजोवाच ततो महाभागवत उद्धवे बदरीङ्गते द्वारवत्यां किमकरोद्भगवान् भूतभावनः। ब्रह्मशापोपसंसृष्टे स्वकुले यादवर्षभः प्रेयसीं सर्वनेत्राणां तनुं स कथमत्यजत्। प्रत्याक्रष्टुन्नयनमबला यत्र मग्नन्न शेकुः कर्णाभिष्टन्न सरति यशो यत्सतामात्मलग्नम्। यच्छ्रीवाक्यं जनयति रतिं कोऽनुमानः कवीनां दृष्ट्वा जिष्णोर्युधिरथगतं यच्च तत्साम्यमीयुः। श्रीशुक उवाच दिवि भुव्यन्तरिक्षे च महोत्पातान् समुत्थितान् दृष्ट्वासीनान् सुधर्मायां कृष्णः प्राह यदूनिदम्। एते घोरा महोत्पाता द्वारवत्यां यमकेतवः मुहूर्तमपि न स्थेयमत्र वो यदुपुङ्गवाः। स्त्रियो बालाश्च वृद्धाश्च शङ्खोद्धारं व्रजन्त्वितः वयं प्रभासं यास्यामो यत्र प्रत्यक्सरस्वती। तत्राभिषिच्य शुचय उपोष्य सुसमाहिताः देवताः पूजयिष्यामस्नपनालेपनार्हणैः। ब्राह्मणांस्तु महाभागान् कृतस्वस्त्ययना वयम्
गोभूहिरण्यवासोभिर्गजाश्वरथवेश्मभिः विधिरेष ह्यरिष्टघ्नो मङ्गलायनमुत्तमम् देवद्विजगवां पूजा भूतेषु परमादया इति सर्वे समाकर्ण्य यदुवृद्धा मधुद्विषः तथेति नौभिरुत्तीर्य प्रभासं प्रययूरथैः तस्मिन् भगवतादिष्टं यदुदेवेन यादवाः चक्रुः परमया भक्त्या सर्वश्रेयोपबृंहितम् ततस्तस्मिन् महापानं पपुर्मैरेयकं मधु दिष्टविभ्रंशितधियो यादवा नष्टमङ्गलाः महापानाभिमत्तानां वीराणां दृप्तचेतसां कृष्णमायाविमूढानां सङ्घर्षः सुमहानभूत् युयुधुः क्रोधसंरब्धा वेलायामाततायिनः धनुर्भिरसिभिर्भल्लैर्गदाभिस्तोमरर्ष्टिभिः पतत्पताकैस्रथकुञ्जरार्वभिः खरोष्ट्रगोभिर्महिषैर्नरैरपि मिथः समेत्याश्वतरैश्च दुर्मदान्यहञ्छरैर्दद्भिरिवद्विपावने प्रद्युम्नसाम्बौ युधिरूढमत्सरा वक्रूरभोजावनिरुद्धसात्यकी सुभद्रसङ्ग्रामजितौ सुचारुगदौ सुमित्रासुरथौ समीयतुः अन्ये च ये वै निषठोल्मुकादयः सहस्रजिच्छतजिद्भानुमुख्याः अन्योन्यमासाद्य मदान्धकारिता जघ्नुर्मुकुन्देन विमोहिता भृशम् दाशार्हवृष्ण्यन्धकभोजसात्वता अध्वर्युदा माधुरशूरसेनाः विसर्जनाः कुकुराः कुन्तयश्च मिथस्तु जघ्नुः सुविसृज्य सौहृदम् पुत्रास्त्वयुध्यन् पितृभिर्भ्रातृभिश्च स्वश्रीयदौहित्रपितृव्यमातुलैः मित्राणि मित्रैः सुहृदः सुहृद्भिर्ज्ञातीं स्त्वहन् ज्ञातय एव मूढाः शरेषु हीयमानेषु भज्यमानेषु धन्वसु शस्त्रेषु क्षीयमाणेषु मुष्टिभिर्जह्रुरेरकाः तावज्रकल्पा अभवन् परिघा मुष्टिना हृताः जघ्नुर्द्विषस्ते कृष्णेन वार्यमाणास्तु तञ्चते प्रत्यनीकं मन्यमाना बलभद्रं च मोहिताः हन्तुं कृतधियो राजन्नापन्ना आततायिनः अथ तावपि संक्रुद्धा उद्यम्य कुरुनन्दन एरका मुष्टिपरिघैश्चरन्तौ जघ्नतुर्युधि ब्रह्मशापोपसृष्टानां कृष्णमायावृतात्मनां स्पर्धाक्षोभः क्षयन्निन्ये वैणवोऽग्निर्यथावनम् एवं सर्वेषु नष्टेषु कुलेषु स्वेषु केशवः उत्तारितो भुवो भार इति मेनेव शेषितः रामः समुद्रवेलायां योगमास्थाय पौरुषम् तत्यजे योगमाविश्य संयोज्यात्मानमात्मनि रामनिर्याणमालोक्य भगवान् देवकीसुतः निशसादधरोपस्थे तूष्णीमासाद्य पिप्पलम् बिभ्रच्चतुर्भुजं रूपं भ्राजिष्णुप्रभया स्वया दिशो वितिमिराः कुर्वन् विधूम इव पावकः श्रीवत्साङ्कं घनश्यामं तप्तहाटकवर्चसं कौशेयाम्बरयुग्मेन परिवीतं सुमङ्गलम् सुन्दरस्मितवक्त्राब्जन्नीलकुन्तलमण्डितं पुण्डरीकाभिरामाक्षं स्फुरन्मकरकुण्डलम् कटिसूत्रब्रह्मसूत्रकिरीटकनकाङ्गदैः हारनूपुरमुद्राभिः कौस्तुभेन विराजितम् वनमालापरीताङ्गं मूर्तिमद्भिर्निजायुधैः कृत्वोरौ दक्षिणं पादमासीनं पङ्कजारुणम् मुसलावशेषायः खण्डकृतेषुर्लुब्धकोजरः मृगाकारं तच्चरणं विव्याधृमृगशङ्कया चतुर्भुजन्तं पुरुषं दृष्ट्वा सकृतकिल्बिषः भीतः पपात शिरसा पादयोरसुरद्विषः व्याध उवाच अजानता कृतमिदं पापेन मधुसूदन
क्षन्तुमर्हसि पापस्य उत्तमश्लोकमेनघ यस्यानुस्मरणं नॄणामज्ञानध्वान्तनाशनम् वदन्ति तस्य ते विष्णो मया साधु कृतं विभो तमाशु जहि वैकुण्ठपाप्मानं मृगलुब्धकम् यथा पुनरहन्त्वेवन्न कुर्यां सदतिक्रमम् यस्यात्मयोगरचितन्न विदुर्विरिञ्च रुद्रादयोऽस्य तनयाः पतयो गिरां ये त्वन्मायया विहतदृष्टय एतदञ्जः किं तस्य ते वयमसद्गतयो गृणीमः। श्रीभगवानुवाच मा भैर्जरत्वमुत्तिष्ठ काम एष कृतो हि मे याहि त्वं मदनुज्ञातः स्वर्गं सुकृतिनां पदम्। श्रीशुक उवाच इत्यादिष्टो भगवता कृष्णेनेच्छाशरीरिणा त्रिः परिक्रम्य तन्नत्वा विमानेन दिवं ययौ दारुकः कृष्णपदवीमन्विच्छन्नाधिगम्यतम् वायुं तुलसिकामोदमाघ्रायाभिमुखं ययौ तन्तत्र तिग्मद्युतिमायुधैर्वृतं ह्यश्वत्थमूले कृतकेतनं पतिम् स्नेहप्लुतात्मा निपपातपादयोरथादवप्लुत्य स बाष्पलोचनः। दारुक उवाच अपश्यतस्ते चरणाम्बुजं प्रभो दृष्टिः प्रनष्टा तमसि प्रविष्टा दिशो न जाने न लभे च शान्तिं यथा निशायामुडुपे प्रनष्टे। श्रीशुक उवाच इति ब्रुवति सूते वैरथो गरुडलाञ्छनः ख उत्पपात राजेन्द्रसाश्वध्वज उदीक्षितः तमन्वगच्छन् दिव्यानि विष्णुप्रहरणानि च तेनातिविस्मितात्मानं सूतमाह जनार्दनः। श्रीभगवानुवाच गच्छद्वारवतीं सूतज्ञातिनान्निधनं मिथः सङ्कर्षणस्य निर्याणं बन्धुभ्यो ब्रूहि मद्दशाम् द्वारकायान्न च स्थेयं भवद्भिश्च स्वबन्धुभिः मया त्यक्तां यदुपुरीं समुद्रः प्लावयिष्यति स्वं स्वं परिग्रहं सर्वे आदाय पितरौ च नः अर्जुनेनान्विताः सर्वे इन्द्रप्रस्थं गमिष्यथ त्वं तु मद्धर्ममास्थाय ज्ञाननिष्ठ उपेक्षकः मन्मायारचनामेतां विज्ञायोपशमं व्रज। श्रीशुक उवाच इत्युक्तस्तं परिक्रम्य नमस्कृत्य पुनः पुनः तत्पादौ शीर्षुपाधाय दुर्मनाः प्रययौ पुरीम्। श्रीशुक उवाच अथ तत्रागमद्ब्रह्मा भवान्या च समं भवः महेन्द्रप्रमुखा देवा मुनयः सप्रजेश्वराः पितरः सिद्धगन्धर्वा विद्याधरमहोरगाः चारणायक्षरक्षांसि किन्नराप्सरसो द्विजाः द्रष्टुकामा भगवतो निर्याणं परमोत्सुकाः गायन्तश्च गृणन्तश्च शौरेः कर्माणि जन्म च ववृषुः पुष्पवर्षाणि विमानावलिभिर्नभः कुर्वन्तः सङ्कुलं राजन् भक्त्या परमया युताः भगवानपि तान् वीक्ष्य विभूतिरात्मनो विभुः संयोज्यात्मनि चात्मानं पद्मनेत्रे न्यमीलयत् लोकाभिरामां स्वतनुन्धारणाध्यानमङ्गलाम् योगधारणया ज्ञेया दग्ध्वा धामा विशत्स्वकम् दिवि दुन्दुभयो नेदुः पेतुः सुमनसश्चखात् सत्यं धर्मो धृतिर्भूतिः कीर्तिः श्रीश्चानुतं ययुः देवादयो ब्रह्ममुखा आविशन्तं स्वधामनि अविज्ञातगतिं कृष्णं दद्दशुश्चातिविस्मिताः सौदामिन्या यथाकाशे यान्त्या भित्त्वा भ्रमण्डलम् गतिर्न लक्ष्यते मर्त्यैस्तथा कृष्णस्य दैवतैः ब्रह्मरुद्रादयस्ते तु दृष्ट्वा योगगतिं हरेः विस्मितास्तां प्रशंसन्तः स्वं स्वं लोकं ययुस्तदा
राजन्परस्य तनुभृज्जननाप्ययेहां मायाविडम्बनमवैः यथा नटस्य सृष्ट्वात्मनेदमनुविश्य विहृत्य चान्ते संवृत्य चात्ममहिमोपरतः सरास्ते मर्त्येन यो गुरुसुतं यमनीतलोकं त्वाञ्चानयच्छरणदः परमास्त्रदग्धम् जिज्ञे पुरेन्तकमपि शतनावनीशः किं स्वावनेश्वरनयन् मृगयोः स्वदेहे तथाप्यशेषस्थितिसम्भवाप्ययेषु अनन्यहेतुर्यदशेषशक्तिधृक् नैच्छत्प्रणेतुं वपुरत्र शेषितं मर्त्येन किं स्वस्य गतिं प्रदर्शयन् य एतां प्रातरुत्थाय कृष्णस्य पदवीं परां प्रयतः कीर्तयेद् भक्त्या तामेवाप्नोत्यनुत्तमाम् दारुको द्वारकामेत्यवसुदेवोऽग्रसेनयोः पतित्वा चरणावस्रैर्न्यषिञ्चत् कृष्णविच्युतः कथयामास निधनं वृष्णीनां कृत्स्नशो नृप तच्छ्रुत्वोद्विग्नहृदया जनाः शोकविमूर्च्छिताः तत्र वै त्वरिता जग्मुः कृष्णविश्लेषविह्वलाः व्यसवश्येरते यत्र ज्ञातयोघ्नन्त आयुधैः देवकी रोहिणी चैव वसुदेवस्तथा सुतौ कृष्णरामावपश्यन्तः शोकार्ता विजहुः स्मृतिम् प्राणांश्च विजहुस्तत्र भगवद्विरहातुराः उपगुह्य पतींस्तातचितामारुरुः स्त्रियः रामपत्न्यश्च तन्देहमुपगुह्याग्निमाविशन् वसुदेवपत्न्यस्तद्गात्रं प्रद्युम्नादीन् हरे स्नुषाः कृष्णपत्न्यो विशन्नग्निं रुग्मिण्याद्यास्तदात्मिकाः अर्जुनः प्रेयसः सख्युः कृष्णस्य विरहातुरः आत्मानं सान्त्वयामास कृष्णगीतैः सदुक्तिभिः बन्धूनान्नष्टगोत्राणामर्जुनः साम्परायिकम् हतानां कारयामास यथा वदनुपूर्वशः द्वारकां हरिणा त्यक्तां समुद्रोप्लावयत्क्षणात् वर्जयित्वा महाराजः श्रीमद्भगवदालयम् नित्यं सन्निहितस्तत्र भगवान् मधुसूदनः स्मृत्याशेषाशुभहरः सर्वमङ्गलमङ्गलः स्त्रीबालवृद्धानादाय हतशेषान् धनञ्जयः इन्द्रप्रस्थं समावेश्य वज्रं तत्राभ्यषेचयत् श्रुत्वा सुहृद्वधं राजन्नर्जुनात्ते पितामहाः त्वां तु वंशधरं कृत्वा जग्मुः सर्वे महापथम् य एतद्देवदेवस्य विष्णोः कर्माणि जन्म च कीर्तयेच्छ्रद्धया मर्त्यः सर्वपापैः प्रमुच्यते इत्थं हरेर्भगवतो रुचिरावतारं वीर्याणि चास्य चरितानि च सत्तमानि अन्यत्र चेह च श्रुतानि गृणन् मनुष्यो भक्तिं परां परमं ह सगतौ लभेत।